एव कल्पिनानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्तीति सैषा भार्गवीवारुणी विद्या परमेभ्यो मन्त्रनिष्ठितः य एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या आशास्तेयं यजमानोऽसौ आयुराशास्ते सुप्रजास्त्वमाशास्ते सजातवनस्यामाशास्ते उत्तरां देवयज्ञामाशास्ते भूयो हविष्करणमाशास्ते दिव्यं धामाशास्ते विश्वं प्रियमाशास्ते यदनेन हविषाशास्ते तदस्यात् तदृध्यात् तदस्मै देवाराधन्तां तदग्निर्देवो देवेभ्यो वदते वयमग्निर्मानुषाः इष्टं च वीतं च उभे च नोऽद्या वा पृथिवी अगुंहतस्माताम् इह गतिर्वामस्येतं च नमो देवेभ्यः। चामरेण विजयामि।